ओम पवित्रम औषधि तीर्थम पुण्यकोटिफलप्रदम ततीर्थ स्नानमात्रेण नश्यन्ते पापराशयः। औषधि तीर्थमग्नाय सर्वरोगविनिर्गताः आत्मशुद्धिंश्च सम्प्राप्य नित्यमुक्ता पवित्रिताः। सुगमे सूल्ग पवित्रम औषधि तीर्थम पुण्यकोटिफलप्रदम ततीर्थ स्नानमात्रेण नश्यन्ते पापराशयः। औषधि तीर्थमग्नाय सर्वरोगविनिर्गताः आत्मशुद्धिंश्च सम्प्राप्य नित्यमुक्ताः पवित्रिताः। मरुत्वनाय वंद महादेवा पोट्री मरुंदु पल्ल मरुंदीश्वरा पोट्री पोट्री। विशेषेण स्मृतं कालविशेषणं अतीव प्रभवात् काचते अक्षय्यात् सन्दते यथा तान्यत्योऽभिसमायन्ति सूरसन्न निवर्तते एवं नानासमुत्थानाः कालासंवत्सरसृदाः अनुसश्च महसश्च सर्वे समवयं तृदं सदे सर्वे समाविष्टाः ऊर्सन्न निवर्तते। सांग्रगण्येट्यायजते द्वादशारत्नीरसना भवति संवत्सरमेवावरुन्धे ऊर्ध्वैमुञ्जाः चित्रानक्षत्रं भवति यदस्वमेधः समृद्ध्यै